सिद्धसाधनं प्रणवो देव सरस्वती वाजेभिर्वाजिनीवती धीनामावित्रवतु। गणेशाय नमः, सरस्वते नमः, श्रीगुरुभ्यो नमः। भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्यन्तु ख्यवीरजत्रः, स्थिरैरङ्गे सुष्ठुभागं शन्तनुभिः व्यशेमदेव हितं यदाय। स्वस्ति न इन्द्र वृद्धश्रवः, स्वस्ति नो पूषा विश्ववेदः, स्वस्ति नोस्तार्स अरिष्टनेमि, स्वस्ति नो बृहस्पतिर्दधातु। राधेयं दिव्यरूपं सुकनलचरितं चम्पेकस्वर्णकान्ति कं कं कोकीलनादं सुचरितमधुरा वाक्ये राधानिनादं झं झं झङ्कारनादं झणरणरणितं मञ्जु मञ्जुळपादं भं भं भङ्कारनादं भ्रमचित भ्रमरा जातु राधानिकुञ्जे। नीलाचलनिवासाय नित्याय परमात्मने बलभद्र सुभद्राय जगन्नाथाय ते नमः। कदाचित् कालिन्दीतटविपिन सङ्गीतकरवो मुदा भीरिनारिवदन कमला स्वादमधुपः रमा शम्भु ब्रह्मामरपति गणेशार्चित पदो जय जगन्नाथ स्वामी नयन पथगामी भवतु मे। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ लोका समस्ता सुखिनो भवन्तु। शान्ति शान्ति शान्तिः, सुशान्तिर्भवतु।